ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। तिङन्तेषु भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे पञ्चाशीतः पाठः अथवा पञ्चाशीतितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चाशीतितमे पाठे तत्र जटझटसङ्घाते जट इति पञ्चोत्तरत्रिशततमात् धातोः आरभ्य भटभृतौ तट उच्छ्राये खटकाङ्क्षायाम् अनटनृत्तौ पिटशब्दसङ्घातयोः हठदीप्तौ षट अवयवे लुटविलोडने चिटपरप्रेक्ष्ये विटशब्दे बिट आक्रोशे हिट इत्यपि केचन वदन्ति इटकिट गतौ कटीगतौ इत्येते धातवः पठिताः। कटीगतौ इत्यत्र कश्चन विशेषः अस्माभिः पठ्यमानः वर्तते। 20-300तमः अयं धातुः कटीगतौ इति। अत्र व्याख्या नाम कटि इत्यत्र मूले अस्माभिः पठितम् ईकारः श्वीजोनिष्ठायाम् इति निषेधार्थः। केचित्तु नाम अपरेषां मते उक्तं तत्र इदितं मत्वा नुमीकृते कण्टतीत्यादि वदन्ति। अन्ये तु इ इति प्रश्लिष्य अयति अयतः अयन्ति इत्यादीनि रूपाणि अपि वदन्ति। तत्र कटि इति एकः धातुः इ इति अपरः धातुः इ इति च अपरः धातुः इति त्रीन् धातून् अत्र कटि इत्यनेन गृह्णन्ति। अतः अयति अयतः अयन्ति इत्यपि वदन्ति। किञ्च तत्र तस्यैव लिटि तत्र अस्माभिः लिटि एव रूपाणि उच्यमानानि आसन्। तत्र इयाय इयतुः इयुः इति प्रथमपुरुषे रूपाणि भवन्ति। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्मिन् विषये एव आसन्। तत्र उक्तवान् तत्र इट्पक्षे रूपमाह इयैथ इति एवं खलु। अग्रे उक्तं थलिद्वित्वे इटिपित्वेन कित्वाभावात् गुणे अयादेशे अभ्यासस्य इयम्। न च अचः परस्मिन् इति गुणस्य स्थानिवत्वेन असवर्णपरत्वाभावात् कथमभ्यासस्य इति वाच्यम् असवर्णग्रहणसामर्थ्यादेव स्थानिवत्वात् प्रसक्तेः। एवञ्च णलि इयाय इत्यत्रापि वृद्धेर्न स्थानिवत्वम्। थलि इडभावपक्षे रूपमाह इयेथ इति थलिद्वित्वे गुणे अभ्यासस्य इयम् अथुसि इयथुः नाम अथुसि परतः इयथुः इति रूपं भवति। तर्हि मध्यमपुरुषस्य एकवचने इयैथ इयेथ इति विकल्पेन रूपद्वयं भारद्वाजनियमं पुरस्कृत्य मध्यस्थानिवद्भावेन काचित् अनिष्टता तत्र आशङ्किता तस्याः परिहारः अपि दृष्टः पठितः। द्विवचने अथुसि व्याख्याता कथयति मूले तनोक्तं व्याख्याता कथयति इयथुः इति। बहुवचनस्य रूपम् इया इति प्रदत्तं वर्तते। तस्य विषये ईषदेव गतपाठे उक्तं व्याख्यां पुरस्कृत्य तु अधुना वयं वदिष्यामः अग्रे। कथयति इयेति व्याख्याता कथयति इयेति
इतः अग्रे पठनीयमस्ति। एतावान् विचारः गते पाठे प्रवृत्तः। अयञ्च 85तमः पाठः अस्माकं क्रमे सम्पन्नः। सम्यक्। अधुना तावत् 86तमः पाठः भ्वादिप्रकरणस्य अस्य अस्माकं क्रमे आरब्धो भवति। सम्यक्। आम्, तर्हि अत्र कथयति अग्रे, थस्य अकारादेशे द्वित्वे, एवं खलु। इ थ इ उत्तरखण्ड से एर्नकाचः इति यण, इय इय इति रूपं सिद्धं। कथयति तर्हि मध्यमपुरुषः अपि सिद्धः खलु। कथं रूपाणि? इयत् इय इथ इयेथ इयथुः इय। इदानीम् उत्तमपुरुषे कथयति अणुत्तमो वा इति णित्वपक्षे आहा इति। अणुत्तमो वा इत्यनेन णित्वं क्रियते खलु। विकल्पेन णलः णित्वं क्रियते खलु। कथयति इयाय, कथयति द्वित्वेन द्वित्वे पित्वेन। द्वित्वं भवति पित्वेन कित्वा भावात् वृद्धौ, एवं खलु। द्वित्वं भवति इ इ कित्वं नास्ति अत्र, वृद्धिः जायते। कित्वा भावात् वृद्धौ इ ऐ आयादेशे इ आय अभ्यासस्य इयं इय आय इयाय इति रूपं भवति। णित्वा मूलेपि इदं रूपं दत्तमस्ति खलु। णित्वा भावे आहा इययेति, एवं खलु। द्वित्वे अर्थात् इ इ पित्वेन कित्वा भावात् गुणे इ ए य अयादेशे इ अय य इति न, इ अय अभ्यासस्य इयम् इय अय इयय इति च रूपं भवति। सम्यक्। अतः इयाय इयय इति तत्र सिद्धिः भवति। तदनन्तरम् अग्रे कथयति वसिमसि च। इदानीं वस् मश्च अवशिष्टः खलु। क्रादिनियमान् नित्यम् इति द्वित्वे उत्तरखण्डस्य एरनेकाचः इति यणि ईव ईम इति रूपं। सम्यक्। एवं रीत्या लिट् लकारस्य रूपाणि अत्र भवन्ति। विशेषः अत्र अस्ति। सम्यक्। अग्रे प्रतिलकारमपि एकमेकं रूपं कथयन्नस्ति व्याख्याता। एता लुट् अस्ति एषः ई धातोः गत्यर्थकस्य। कथं रूपाणि तर्हि अन्यानि? एता एतारो एतारः एतासि एतास्थः एतास्थः एतास्मि एतास्वः एतास्मः। लृटि अपि कथयन्नस्ति एष्यति एष्यति एष्यतः एष्यन्ति एष्यसि एष्यथः एष्यथ एष्यामि एष्यावः एष्यामः। ततः लोटि अयतु अयतात् अयताम् अयन्तु अय अयतात् अयतम् अयत अयानि अयाव अयामः। ततः लङ् लङः एकं रूपं दत्तवान् आयत् आयत् आयताम् आयन् आयथ नैव आयः आयतम् आयत आयम् आयाव आयाम। विधिलिङ्गकारः। अयेत अयेताम् अयेयुः अयेः अयेतम् अयेत अयेयम् अयेव अयेम। अग्रे कथयति आशीर्लिङ्गि तु अकृसार्वधातुकयोः इति दीर्घात् इयात्। अकृसार्वधातुकयोः दीर्घः इति पूर्वं पठितं खलु। अतः गुणः न भवति, अतः अयादेशोऽपि न भवति, अतः दीर्घः भवति इ इति धातोः। अतः इयात् इयास्ताम् इयासुः इयाः इयास्तम् इयास्त इयासम् इयास्व इयास्म। सिचिवृद्धिः ऐषीत् नाम सिचिवृद्धिः भवति। सिचिवृद्धिः परस्मैपदेषु। अतः ऐषीत् ऐशिष्टाम् ऐशिषुः ऐषीः ऐशिष्टम् ऐशिष्ट ऐशिषम् ऐष्व ऐशिष्व ऐशिष्म। अथवा असङ्गतम् उच्यमानमस्ति वा मया? ऐषीत्
तत्र कथं भवति? अपठीत् अपठिष्टाम् अपठिषुः अपठिष्टाम् ऐषीत् ऐषीत् ऐष्टाम् इति भविष्यति। ऐषीत् ऐष्टाम् ऐषुः एवं भविष्यति। ऐषीः ऐष्टम् ऐष्ट ऐषम् ऐष्व ऐषु एवं रूपाणि भविष्यन्ति। लृङि ऐष्यत् ऐष्यताम् ऐष्यन् ऐष्यः ऐष्यतम् ऐष्यत ऐष्यम् ऐष्याव ऐष्याम एवं रूपाणि अवगन्तव्यानि। सम्यक्। ततः दीर्घस्य द्विती इति अग्रे कथयन्नस्ति। एवं खलु? तत्र एकवचने नाम लटि तु अत्र अयति इत्येवमेव रूपाणि भविष्यन्ति। यथा ई धातोः ह्रस्व ई रूपस्य धातोः अयति इति रूपं जातं खलु, तद्वत् अत्र रूपं समानम् अस्ति। लटि तु कथं रूपाणि? अयति अयतः अयन्ति अयसि अयतः अयथ अयामि अयावः अयाम, यतोहि गुणः भविष्यति तावदेव। मूले उक्तं दीर्घस्य तु नाम लिटि विशेषः उच्यमानः वर्तते। दीर्घस्य त्विति नाम दीर्घस्य तु इजादेश्च इति आमि अयाञ्चकार इति उदाहरन्ति। कथयति व्याख्याता दीर्घस्य ई धातोः इत्यर्थः। तस्य लिटं वर्जयित्वा लडादिषु पूर्ववत् नाम लिटं वर्जयित्वा लडादिषु तु सर्वाणि रूपाणि पूर्ववदेव वर्तन्ते। लिटि विशेषः वर्तते तदेव लिटिविशेषमाह अयाञ्चकार। कथयति ई धातोः आमि गुणे अयादेशः अनुप्रयोगश्च। सम्यक्। अतः कथं रूपाणि? आम् अयाञ्चकार अयाञ्चक्रतुः अयाञ्चक्रुः अयान् चकर्थ अयाञ्चक्रतुः अयाञ्चक्र अयाञ्चकार अयाञ्चकर अयाञ्चकृव अयाञ्चकृम भूधातोः अपि अनुप्रयोगः भविष्यति। अयां बभूव अयां बभूवतुः अयां बभूवुः अयां बभूविथ अयां बभूवथुः अयां बभूव अयां बभूविव अयां बभूविम अयां बभूविव अयां बभूविम अस्धातोः अपि अनुप्रयोगः। अयामास अयामासतुः अयामासुः अयामासिथ अयामासथुः अयामास अयामास अयामासिव अयामासिम। अग्रे ऐता ऐतारोः ऐता ऐतारो ऐतारः ऐतासि ऐतास्थः ऐतास्थ ऐतास्मि ऐतास्वः ऐतास्मः इति लिटि रूपाणि। सम्यक्। तदनन्तरं अग्रे परन्तु पूर्वं लुटि खलु रूपाणि अपेक्षितानि। पूर्वं व्याख्यात्रा किमुक्तं? व्याख्यात्रा तु ऐता एता इत्युक्तं खलु, एता एष्यति इति। अतः कथम् ई इति अस्ति खलु, तस्य तास् परतः भवति खलु, एवम्। अतः एता इत्येव स्यात् खलु। ई तास् आ गुणः अयादेशाय निमित्तं किमपि नास्ति खलु। अतः अत्र एता एतारु एतारः एतासि एतास्थः एतास्थ एतास्मि एतास्वः एतास्मः इत्येवमेव रूपाणि। लृटि एष्यति एष्यतः एष्यन्ति एष्यसि एष्यतः एष्यत एष्यामि एष्यावः एष्यामः। लोटि अयतु अयतात् अयताम अयन्तु अय अयतात् अयतम् अयत अयानि अयाव अयाम। लङि तदेव आडागमः वृत्तिश्च आयत् आयताम् आयन् आयः आयतम् आयत आयम् आयाव आयाम। आशीलिङ्गि इयात् इयास्तम् इयासु इयाः इयास्तम् इयास्त इयासम् इयास्व इयास्म। ततश्च नाम लुङि ऐषीत् एवं खलु। अत्रापि तदेव वृद्धिः अन्यानि कार्याणि च पूर्ववतेव। अतः ऐषीत् ऐषीत् ऐष्टाम् एवं खलु। ऐषीत् ऐष्टाम् ऐषुः ऐषीः ऐष्टमैष्ट ऐषम् ऐष्व ऐष्म। लृटि ऐष्यत् ऐष्यत् एवम् ऐष्यत् ऐष्
नैव कथम् आम् ऐष्यत् ऐष्यताम् ऐष्यन् ऐष्यः ऐष्यतम् ऐष्यथ ऐष्यम् ऐष्याव ऐष्याम एवं खलु यतो लडादिषु पूर्वति इत्युक्तं खलु अतः अन्यत्रापि तथैव खलु इदानीं यथा लृङ् वर्तते स्य इति भवति ऐ नाम तत्र धातोः गुणः भवति ए इति सार्वधातुकार्धधातुकयोः अतः वृद्धिः भवति ऐष्यत् इत्यादीनि च रूपाणि भवन्ति इति कश्चन विशेषः अत्र दृष्टः कटी एवं कटी इति धातौ तत्र त्रयः धातवः भवन्ति इति सिद्धान्तः दृष्टः सम्यक् इदानीम् अग्रे धातुः भवति कुडिवैकल्ये मूले उक्तं खलु कुडिवैकल्ये कुण्डते इति उदाहे गतं व्याख्याता कथयति वैकल्यम् अविवेकः इत्याहुः अपूर्णभावः वा इति मूले च उक्तं नाम कुण्डते दाहार्थे कुडिदाहे इति तु गतं तत्तु आत्मनेपदेषु पठितः सः धातुः इति भावः अतः कथमत्र रूपाणि इदित्वान्नं भविष्यति अतः कुण्डति कुण्डतः कुण्डन्ति कुण्डसि कुण्डतः कुण्डतः कुण्डामि कुण्डावः कुण्डामः तदनन्तरं लिट् चुकुण्ड चुकुण्डतुः चुकुण्डुः चुकुण्डिथ चुकुण्डतुः चुकुण्ड चुकुण्ड चुकुण्डिव चुकुण्डिम लुट् कुण्डिता कुण्डितारो कुण्डितारः कुण्डितासि कुण्डितास्थः कुण्डितास्थः कुण्डितास्मि कुण्डितास्वः कुण्डितास्मः लृट् कुण्डिष्यति कुण्डिष्यतः कुण्डिष्यन्ति कुण्डिष्यसि कुण्डिष्यतः कुण्डिष्यथः कुण्डिष्यामि कुण्डिष्यावः कुण्डिष्यामः लोट् कुण्डतु कुण्डतात् कुण्डतां कुण्डन्तु कुण्डतात् कुण्डतं कुण्डत कुण्डानि कुण्डाव कुण्डाम लङ् अकुण्डत् अकुण्डताम् अकुण्डन् अकुण्डः अकुण्डतम् अकुण्डत अकुण्डम् अकुण्डाव अकुण्डाम लिङ् कुण्डेतु कुण्डेतां कुण्डेयुः कुण्डेः कुण्डेतं कुण्डेत कुण्डेयं कुण्डेव कुण्डेम आशिलिङ् कुण्ड्यात् कुण्ड्यास्तां कुण्ड्यासुः कुण्ड्याः कुण्ड्यास्तं कुण्ड्यास्त कुण्ड्यासं कुण्ड्यास्व कुण्ड्यास्म लुङ् अकुण्डीत् अकुण्डिष्टाम् अकुण्डिषुः अकुण्डीः अकुण्डिष्टम् अकुण्डिष्ट अकुण्डिषम् अकुण्डिष्व अकुण्डिष्म लृङ् अकुण्डिष्यत् अकुण्डिष्यताम् अकुण्डिष्यन् अकुण्डिष्यः अकुण्डिष्यतम् अकुण्डिष्यत अकुण्डिष्यम् अकुण्डिष्याव अकुण्डिष्याम लुट् कुण्डिता कुण्डितारो कुण्डितारः कुण्डितासि कुण्डितास्थः कुण्डितास्थ कुण्डितास्मि कुण्डितास्वः कुण्डितास्मः लृट् लृङ् लृङ् नैव लृट् लुटि जातं खलु इदानीं लृटि कुण्डिष्यति कुण्डिष्यतः कुण्डिष्यन्ति कुण्डिष्यसि कुण्डिष्यथः कुण्डिष्यतः कुण्डिष्यामि कुण्डिष्यावः कुण्डिष्यामः लुङ् कुण्डतु कुण्डतात् कुण्डतां कुण्डन्तु कुण्डतात् कुण्डतं कुण्डत कुण्डानि कुण्डाव कुण्डामः लङ् अकुण्डत अकुण्डताम् अकुण्डन् अकुण्डः अकुण्डतम् अकुण्डत अकुण्डम् अकुण्डाव अकुण्डाम विधिलिङ् कुण्डेतु कुण्डेतां कुण्डेयुः कुण्डेः कुण्डेतं कुण्डेत कुण्डेयं कुण्डेव कुण्डेम आठिलिङ् कुण्ड्यात् कुण्ड्यास्तां कुण्ड्यासुः कुण्ड्याः कुण्ड्यास्तं कुण्ड्यास्त कुण्ड्यासं कुण्ड्यास्व कुण्ड्यास्म लुङ् अकुण्डीत अकुण्डिष्टाम् अकुण्डिषुः अकुण्डीः अकुण्डिष्टम् अकुण्डिष्ट अकुण्डिषम् अकुण्डिष्व अकुण्डिष्म लृङ् अकुण्डिष्यत् अकुण्डिष्यताम् अकुण्डिषन् अकुण्डिष्यः अकुण्डिष्यतम् अकुण्डिष्यत अकुण्डिष्यम् अकुण्डिष्याव अकुण्डिष्याम सम्यक् अग्रे अस्ति कथयति मुडप्रुडमर्दन इत्यादि मूले उक्तं खलु मुडप्रुडमर्दने मर्दनार्थे एतद्धातुद्वयम् अस्ति सम्यक् कथयति स्पष्टम् इति अग्रे तत्र एतद्धातुद्वयस्य रूपाणि वदामः अदु मुड् इत्यस्य वदामः लघुपदः वर्तते अतः गुणः भवति मर्दनार्थे भवति आम् मोडति मोडतः मोडन्ति मोडसि मोडथः मोडथ मोडामि मोडावः मोडामः लिट् मुमोड मुमुडतुः मुमुडुः मुमोडिथ मुमुडथुः मुमुडुः मुमुड मुमोड मुमुडिव मुमुडिम लुट् लोट् नैव लुट् मोडिता मोडितारो मोडितारः मोडितासि मोडितास्थः मोडितास्थ मोडितास्मि मोडितास्वः मोडितास्मः लृट् मोडिष्यति मोडिष्यतः मोडिष्यन्ति मोडिष्यसि मोडिष्यथः मोडिष्यथः मोडिष्यामि मोडिष्यावः मोडिष्यामः लोट् मोडतु मोडतात् मोडतां मोडन्तु मोड मोडतात् मोडतं मोडत मोडानि मोडाव मोडामः
लङ् अमोडत् अमोडताम् अमोडन् अमोडः अमोडतम् अमोडत अमोडम् अमोडाव अमोडाम लिङ् मोडेत् मोडेतां मोडेयुः मोडेः मोडेतं मोडेत मोडेयं मोडेव मोडेम आशिलिङ् मुड्यात् मुड्यास्तां मुड्यासु मुड्याः मुड्यास्तु मुड्यास्तु मुड्यासं मुड्यास्व मुड्यास्म लुङ् अमोडीत् अमोडिष्टाम् अमोडिषुः अमोडीः अमोडिष्टम् अमोडिष्ट अमोडिशम् अमोडिष्व अमोडिष्म लृङ् अमोडिष्यत् अमोडिष्यताम् अमोडिष्यन् अमोडिष्यः अमोडिष्यतम् अमोडिष्यत अमोडिष्यम् अमोडिष्याव अमोडिष्याम तदनन्तरं प्रुड इति अस्ति खलु अत्रापि लघुपदत्वात् गुणः भवति प्रोडति प्रोडतः प्रोडन्ति प्रोडसि प्रोडतः प्रोडतः प्रोडामि प्रोडावः प्रोडामः मर्दनार्थे पुप्रोड लिट् पुप्रोड पुप्रुडतुः पुप्रुडुः पुप्रोड एवं नाम तत्र द्विवचने प्रोड अतुस् प्रोड प्रोड अतुस् पोप्रोड अतुस् पुप्रोड अतुस् एवं खलु तदनन्तरं पुप्रोडतुः इति भवेत् एवमेव गतधातुः अपि मुमोडतुः मुमोडुः नैव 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 तथा न कितपर्कत्वमस्ति अतः गुणः न भविष्यति सम्यक् सम्यक् अतः पुप्रुडतुः इत्येव पुप्रुडतुः पुप्रुडुः मध्यमपुरुषे पुप्रोडिथ पुप्रुडथुः पुप्रुड पुप्रोड पुप्रुडिव पुप्रुडिम इति लिट् लोट् प्रोडिता प्रोडितारो प्रोडितारः प्रोडितासि प्रोडितास्तः प्रोडितास्त प्रोडितास्मि प्रोडितास्वः प्रोडितास्मः पृट् प्रोडिष्यति प्रोडिष्यतः प्रोडिष्यन्ति प्रोडिष्यसि प्रोडिष्यतः प्रोडिष्यतः प्रोडिष्यामि प्रोडिष्यावः प्रोडिष्यामः अग्रे लोट् प्रोडतु प्रोडतात् प्रोडतां प्रोडन्तु प्रोडतात् प्रोडतं प्रोडत प्रोडानि प्रोडाव प्रोडाम लङ् अप्रोडत अप्रोडताम् अप्रोडन् प्रोडः प्रोडतम् अप्रोडत प्रोडम् अप्रोडाव प्रोडाम विधिलिङ् प्रोडेत् प्रोडेतां प्रोडेयुः प्रोडेः प्रोडेतं प्रोडेत प्रोडेयं प्रोडेव प्रोडेया प्रोडेव प्रोडेम आशिलिङ् पुड्यात् पुड्यास्तां पुड्यासुः यासुटः कित्वात् लघुपदगुणः न पुड्यात् पुड्यास्तां पुड्यासुः पुड्याः पुड्यास्तं पुड्यास्त पुड्यासं पुड्यास्व पुड्यास्म लङ् नैव लुङ् अप्रोडित अप्रोडिष्टाम् अप्रोडिषुः अप्रोडिः अप्रोडिष्टम् अप्रोडिष्ट अप्रोडिशम् अप्रोडिष्व अप्रोडिष्म लृङ् अप्रोडिष्यत अप्रोडिष्यताम् अप्रोडिष्यन् अप्रोडिष्यः अप्रोडिष्यतम् अप्रोडिष्यत अप्रोडिष्यम् अप्रोडिष्याव अप्रोडिष्याम ततः चुडि अल्पी भावे इति अस्ति अग्रे धातुः आम् अस्य रूपाणि अधुना वदामः अत्रापि तदेव इदित्वात् नुम् अल्पी भावे चुण्डति चुण्डतः चुण्डन्ति चुण्डसि चुण्डथः चुण्डथः चुण्डामि चुण्डावः चुण्डामः ततः च लिट् चुण्ड चुचुण्ड चुचुण्डतुः चुचुण्डुः चुचुण्डिथ चुचुण्डथुः चुचुण्ड चुचुण्ड चुचुण्डिव चुचुण्डिम लोट् चुण्डिता चुण्डितारो चुण्डितारः चुण्डितासि चुण्डितास्थ चुण्डितास्थ चुण्डितास्मि चुण्डितास्व चुण्डितास्मः लृट् क्षन्तव्य लुटि लुटि उक्तानि अधुना लृटि चुण्डिष्यति चुण्डिष्यतः चुण्डिष्यन्ति चुण्डिष्यसि चुण्डिष्यतः चुण्डिष्यतः चुण्डिष्यामि चुण्डिष्यावः चुण्डिष्यामः लोट् चुण्डतु चुण्डतात् चुण्डतां चुण्डन्तु चुण्डचुण्डता चुण्डचुण्डतात् चुण्डतं चुण्डत चुण्डानि चुण्डाव चुण्डाम लङ् अचुण्डत् अचुण्डताम् अचुण्डन् अचुण्डः अचुण्डतम् अचुण्डत अचुण्डम् अचुण्डाव अचुण्डाम लिङ् चुण्डे चुण्डेतां चुण्डेयुः चुण्डेः चुण्डेतं चुण्डेत चुण्डेयं चुण्डेव चुण्डेम आशिलिङ् चुण्ड्या चुण्ड्यास्तां चुण्ड्यासुः चुण्ड्याः चुण्ड्यासं चुण्ड्यास चुण्ड्यासं चुण्ड्यासु चुण्ड्यास्म लङ् नैव लुङ् अचुण्डीत् अचुण्डिष्टाम् अचुण्डिषुः अचुण्डीः अचुण्डिष्टम् अचुण्डिष्ट अचुण्डिषम् अचुण्डिषम् अचुण्डिष्व अचुण्डिष्म आशिलिङ् अचुण्डिष्यत् अचुण्डिष्यताम् अचुण्डिष्यन् अचुण्डिष्यः अचुण्डिष्यतम् अचुण्डिष्यत अचुण्डिष्यम् अचुण्डिष्याव अचुण्डिष्याम अग्रे धातुः वर्तते चुडिखण्डने मुडिखण्डने खण्डनार्थे भवति पुटि च इत्येके अतः मुण्डति पुण्डति एकमेकं रूपं मूले प्रदत्तं वर्तते सम्यक् मुडि इत्यस्य आदौ वदामः मुण्डति मुण्डतः मुण्डन्ति मुण्डसि मुण्डथः मुण्डथ मुण्डामि मुण्डावः मुण्डामः सम्यक्
लिट् मुमुण्ड मुमुण्डतुः मुमुण्डुः मुमुण्ड मुमुण्डथुः मुमुण्डिथ मुमुण्डथुः मुमुण्ड मुमुण्ड मुमुण्डिव मुमुण्डिम लुट् मुण्डिता मुण्डितारो मुण्डितारः मुण्डितासि मुण्डितास्तः मुण्डितास्त मुण्डितास्मि मुण्डितास्वः मुण्डितास्मः लृट् मुण्डिष्यति मुण्डिष्यतः मुण्डिष्यन्ति मुण्डिष्यसि मुण्डिष्यतः मुण्डिष्यतः मुण्डिष्यामि मुण्डिष्यावः मुण्डिष्यामः लोट् मुण्डतु मुण्डतात् मुण्डतां मुण्डन्तु मुण्ड मुण्डतात् मुण्डतं मुण्डत मुण्डानि मुण्डाव मुण्डाम लङ् अमुण्डत् अमुण्डताम् अमुण्डन् अमुण्डः अमुण्डतम् अमुण्डत अमुण्डम् अमुण्डे अमुण्डम् अमुण्डाव अमुण्डाम लिङ् मुण्डेत् मुण्डेतां मुण्डेयुः मुण्डेः मुण्डेत मुण्डेत मुण्डे मुण्डेव मुण्डेम आशिलिङ् मुण्ड्यात् मुण्ड्यास्तां मुण्ड्यासुः मुण्ड्याः मुण्ड्यास्त मुण्ड्यास मुण्ड्यास मुण्ड्यास्व मुण्ड्यास्म लुङ् अमुण्डीत् अमुण्डिष्टाम् अमुण्डिषुः अमुण्डीः अमुण्डिष्टम् अमुण्डिष्ट अमुण्डिषम् अमुण्डिष्व अमुण्डिष्म लृङ् अमुण्डिष्यत अमुण्डिष्यताम् अमुण्डिष्यन् अमुण्डिष्यः अमुण्डिष्यतम् अमुण्डिष्यत अमुण्डिष्यम् अमुण्डिष्याव अमुण्डिष्याम ततः पुडि इत्येके इति उक्तवन्तः खलु अतः तत्र कथं रूपाणि पुण्डति पुण्डतः पुण्डन्ति पुण्डसि पुण्डतः पुण्डतः पुण्डामि पुण्डावः पुण्डामः लिटि पुपुण्ड पुपुण्डतुः पुपुण्डुः पुपुण्डिथ पुपुण्डथुः पुपुण्ड पुपुण्ड पुपुण्डिव पुपुण्डिम लुट् पुण्डिता पुण्डितार पुण्डितारः पुण्डितासि पुण्डितास्तः पुण्डितास्त पुण्डितास्मि पुण्डितास्वः पुण्डितास्मः लृट् पुण्डिष्यति पुण्डिष्यतः पुण्डिष्यन्ति पुण्डिष्यसि पुण्डिष्यतः पुण्डिष्यतः पुण्डिष्यामि पुण्डिष्यावः पुण्डिष्यामः लोट् पुण्डतु पुण्डतात् पुण्डतां पुण्डन्तु पुण्डपुण्डतात् पुण्डतं पुण्डत पुण्डानि पुण्डाव पुण्डाम लङ् अपुण्डत् अपुण्डताम् अपुण्डन् अपुण्डः अपुण्डतम् अपुण्डत अपुण्डम् अपुण्डाव अपुण्डाम लिङ् पुण्डेत् पुण्डेतां पुण्डेयुः पुण्डेः पुण्डेतं पुण्डेत पुण्डेयं पुण्डेव पुण्डेम आशिलिङ् पुण्ड्यात् पुण्ड्यास्तां पुण्ड्यासुः पुण्ड्याः पुण्ड्यास्तं पुण्ड्यास्त पुण्ड्यासं पुण्ड्यास्व पुण्ड्यास्म लुङ् अपुण्डीत अपुण्डिष्टाम् अपुण्डिषुः अपुण्डीः अपुण्डिष्टम् अपुण्डिष्ट अपुण्डिषि अपुण्डिषम् अपुण्डिष्व अपुण्डिष्म लिङ् नैव लृङ् अपुण्डिष्यत अपुण्डिष्यताम् अपुण्डिष्यन् अपुण्डिषः अपुण्डिष्यतम् अपुण्डिष्यत अपुण्डिषम् अपुण्डिष्याव अपुण्डिष्याम सम्यक् अग्रे रुटि लुटि स्तेये स्तेयः नाम चौर्यं चौर्यकरणार्थे एतद्धातुद्वयं भवति सकर्मकत्वमेव आम् अतः रुटि इति त्वान्नुं अग्रे किमपि उक्तमस्ति रुठि लुठि इत्येके नाम रुठि एतद्धातुद्वयमेव केचन रुठि लुठि इत्यपि पठन्ति अतः सर्वेषामपि रूपाणि वदामः चिन्ता मास्तु रुटि इत्यस्य आदौ रुटि लुटि रुटि इत्यस्य आदौ तर्हि रुण्टति रुण्टतः रुण्टन्ति रुण्टसि रुण्टतः रुण्टतः रुण्टामि रुण्टावः रुण्टामः एवं खलु चौर्यार्थे लिट् रुरुण्ट रुरुण्टतुः रुरुण्टुः रुरुण्टिथ रुरुण्टथुः रुरुण्ट रुरुण्ट रुरुण्टिव रुरुण्टिम लुट् रुण्टिता रुण्टितारो रुण्टितारः रुण्टितासि रुण्टितास्तः रुण्टितास्त रुण्टितास्मि रुण्टितास्वः रुण्टितास्मः लृट् रुण्टिष्यति रुण्टिष्यतः रुण्टिष्यन्ति रुण्टिष्यसि रुण्टिष्यतः रुण्टिष्यतः रुण्टिष्यामि रुण्टिष्यावः रुण्टिष्यामः लोट् रुण्टतु रुण्टतात् रुण्टतां रुण्टन्तु रुण्ट रुण्टतात् रुण्टता रुण्टतं रुण्टत रुण्टानि रुण्टाव रुण्टाम लङ् अरुण्टत् अरुण्टताम् अरुण्टन् अरुण्टः अरुण्टतम् अरुण्टत अरुण्टम् अरुण्टाव अरुण्टाम लिङ् रुण्टेत् रुण्टेतां रुण्टेयुः रुण्टेः रुण्टेतं रुण्टेत रुण्टेयं रुण्टेव रुण्टेम आशीर्लिङ् रुण्ट्यात् रुण्ट्यास्तां रुण्ट्यासुः रुण्ट्याः रुण्ट्यास्तं रुण्ट्यास्त रुण्ट्यासं रुण्ट्यास्व रुण्ट्यास्म लुङ् अरुण्टीत अरुण्टिष्टाम् अरुण्टिषुः अरुण्टिः अरुण्टिष्टम् अरुण्टिष्ट अरुण्टिषम् अरुण्टिष्व अरुण्टिष्म लृङ् अरुण्टिष्यत अरुण्टिष्यताम् अरुण्टिषन् अरुण्टिषः अरुण्टिषतम् अरुण्टिषत अरुण्टिषम् अरुण्टिषाव अरुण्टिष्याम रुठि नैव रुटि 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 लुटि रुटि लुटि जातं खलु इदानीं रुटि लुठि रुठि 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 लुठि इत्यपि वर्तते इति भावः नैव परन्तु एतावत् अस्माभिः रुट् इत्यस्य एव उक्तं खलु इदानीं लुट् इत्यस्यापि वक्तव्यानि खलु रूपाणि अतः लुट् इत्यस्य रूपाणि कथं तदेव लुण्टति लुण्टतः लुण्टन्ति लुण्टसि लुण्टतः लुण्टत लुण्टामि लुण्टावः लुण्टामः
लुलुण्ट लुलुण्टतुः लुलुण्टुः लुलुण्ट लुलुण्टितः लुलुण्टथुः लुलुण्ट लुलुण्ट लुलुण्टिव लुलुण्टिम लुट् लुण्टिता लुण्टितारो लुण्टितारः लुण्टितासि लुण्टितास्ता लुण्टितास्ता लुण्टितास्मि लुण्टितास्व लुण्टितास्मः लृट् लुण्टिष्यति लुण्टिष्यतः लुण्टिष्यन्ति लुण्टिष्यसि लुण्टिष्यतः लुण्टिष्यथः लुण्टिष्यामि लुण्टिष्यावः लुण्टिष्यामः लोट् लुण्टतु लुण्टतातु लुण्टतां लुण्टन्तु लुण्टतातु लुण्टतं लुण्टत लुण्टानि लुण्टाव लुण्टाम लङ् अलुण्टत् अलुण्टताम् अलुण्टन् अलुण्टः अलुण्टतम् अलुण्टत अलुण्टम् अलुण्टाव अलुण्टाम लिङ् लुण्टेत् लुण्टेतां लुण्टेयुः लुण्टेः लुण्टेतं लुण्टेय लुण्टेः लुण्टेतं लुण्टेत लुण्टेयं लुण्टेव लुण्टेम आशलिङ् लुण्ट्यात् लुण्ट्यास्तां लुण्ट्यासु लुण्ट्याः लुण्ट्यास्तं लुण्ट्यास्त लुण्ट्यासं लुण्ट्यास्व लुण्ट्यास्म ततश्च लुङ् अलुण्टीत् अलुण्टिष्टाम् अलुण्टुषि अलुण्टिषु अलुण्टिः अलुण्टिष्टम् अलुण्टिष्ट अलुण्टिषम् अलुण्टिष्व अलुण्टिष्म आशलिङ् नैव लृङ् अलुण्टिष्यत् अलुण्टिष्यताम् अलुण्टिष्यन् अलुण्टिष्यः अलुण्टिष्यता अलुण्टिष्यतम् अलुण्टिष्यत अलुण्टिष्यम् अलुण्टिष्याव अलुण्टिष्याम सम्यक् तदेव रुठि लुठि इत्येके तर्हि रुठि इति यदि स्यात् तर्हि कथम् आम् तत्र रुण्ठति रुण्ठतः रुण्ठन्ति रुण्ठसि रुण्ठतः रुण्ठतः रुण्ठामि रुण्ठावः रुण्ठामः रुरुण्ठ रुरुण्ठ लिट् रुरुण्ठ रुरुण्ठतुः रुरुण्ठ रुरुण्ठ रुरुण्ठतुः रुरुण्ठुः रुरुण्ठिथ रुरुण्ठतुः रुरुण्ठ रुरुण्ठ रुरुण्ठिव रुरुण्ठिम ततः लट् लुट् रुण्ठिता रुण्ठितारो रुण्ठितारः रुण्ठितासि रुण्ठितास्तः रुण्ठितास्तः रुण्ठितास्मि रुण्ठितास्व रुण्ठितास्मः लृट् रुण्ठिष्यति रुण्ठिष्यतः रुण्ठिष्यन्ति रुण्ठिष्यसि रुण्ठिष्यतः रुण्ठिष्यतः रुण्ठिष्यामि रुण्ठिष्यावः रुण्ठिष्यामः लोट् रुण्ठतु रुण्ठतात् रुण्ठतां रुण्ठन्तु रुण्ठ रुण्ठतात् रुण्ठतं रुण्ठत रुण्ठानि रुण्ठाव रुण्ठाम लङ् अरुण्ठत् अरुण्ठताम् अरुण्ठन् अरुण्ठः अरुण्ठतम् अरुण्ठत अरुण्ठम् अरुण्ठाव अरुण्ठाम लिङ् रुण्ठेत् रुण्ठेतां रुण्ठेयुः रुण्ठे रुण्ठेतं रुण्ठेत रुण्ठेयं रुण्ठेव रुण्ठेम आशिलिङ् रुण्ठ्यात् रुण्ठ्यास्तां रुण्ठ्यासुः रुण्ठ्याः रुण्ठ्यास्तं रुण्ठ्यास्त रुण्ठ्यासं रुण्ठ्यासव रुण्ठ्यास्म ततः लुङ् अरुण्ठीत् अरुण्ठिष्टाम् अरुण्ठिषुः अरुण्ठीः अरुण्ठिष्टम् अरुण्ठिष्ट अरुण्ठिषम् अरुण्ठिष्व अरुण्ठिष्म लृङ् अरुण्ठिष्यत् अरुण्ठिष्यताम् अरुण्ठिष्यन् अरुण्ठिष्यः अरुण्ठिष्यतम् अरुण्ठिष्यत अरुण्ठिषम् अरुण्ठिष्याव अरुण्ठिष्याम सम्यक् लुठि इत्येके इत्यपि कथयति खलु अतः लुठि इत्यस्य तदेव लुण्ठति लुण्ठतः लुण्ठन्ति लुण्ठसि लुण्ठतः लुण्ठथ लुण्ठामि लुण्ठावः लुण्ठामः तदनन्तरं लिट् लुलुण्ठ लुलुण्ठतुः लुलुण्ठुः लुलुण्ठिथ लुलुण्ठथुः लुलुण्ठ लुलुण्ठ लुलुण्ठिव लुलुण्ठिम सम्यक् लुट् अस्ति अग्रे लुण्ठिता लुण्ठितारो लुण्ठितारः लुण्ठितासि लुण्ठितास्तः लुण्ठितास्तः लुण्ठितास्मि लुण्ठितास्वः लुण्ठितास्मः लृट् लुण्ठिष्यति लुण्ठिष्यतः लुण्ठिष्यन्ति लुण्ठिष्यसि लुण्ठिष्यथः लुण्ठिष्यत लुण्ठिष्यामि लुण्ठिष्यावः लुण्ठिष्यामः लोट् लुण्ठतु लुण्ठतात् लुण्ठतां लुण्ठन्तु लुण्ठ लुण्ठतात् लुण्ठतं लुण्ठत लुण्ठानि लुण्ठाव लुण्ठामः लङ् अलुण्ठत् अलुण्ठतम् अलुण्ठत् अलुण्ठताम् अलुण्ठन् अलुण्ठ अलुण्ठः अलुण्ठतम् अलुण्ठत अलुण्ठम् अलुण्ठाव अलुण्ठाम तदनन्तरम् आशीर्लिङ् एवं खलु नैव लिङ्लकारः लुण्ठेत् लुण्ठेतां लुण्ठेयुः लुण्ठेः लुण्ठेतं लुण्ठेत लुण्ठेयं लुण्ठेव लुण्ठेम आशीर्लिङ्लकारः लुण्ठ्यात् लुण्ठ्यास्तां लुण्ठ्यासुः लुण्ठ्याः लुण्ठ्यासं लुण्ठ्यास लुण्ठ्यासं लुण्ठ्यास्व लुण्ठ्यास्म तदनन्तरं लुङ्लकारः अलुण्ठीत अलुण्ठिष्टाम् अलुण्ठिषुः अलुण्ठीः अलुण्ठिष्टम् अलुण्ठिष्ट अलुण्ठिषम् अलुण्ठिष्व अलुण्ठिष्म लृङ् अलुण्ठिष्यत् अलुण्ठिषताम् अलुण्ठिषन् अलुण्ठिषः अलुण्ठिषतम् अलुण्ठिषत अलुण्ठिषम् अलुण्ठिष्याव अलुण्ठिष्याम सम्यक् तदनन्तरं कथयति रुडि लुडि इत्यपरे रुडि इत्येवं रूपेणापि अयं धातुः वर्तते अतः तत्र कथं रूपाणि रुण्डति रुण्डतः रुण्डन्ति रुण्डसि रुण्डतः रुण्डथ रुण्डामि रुण्डावः रुण्डामः लिट् रुरुण्ड रुरुण्डतुः रुरुण्डुः रुरुण्डिथ रुरुण्डथुः रुरुण्ड रुरुण्ड रुरुण्डिव रुरुण्डिम
ततः लुट् रुण्डिता रुण्डितारो रुण्डितारः रुण्डितासि रुण्डितास्ता रुण्डितास्ता रुण्डितास्मि रुण्डितास्वः रुण्डितास्मः लृट् रुण्डिष्यति रुण्डिष्यतः रुण्डिष्यन्ति रुण्डिष्यसि रुण्डिष्यतः रुण्डिष्यतः रुण्डिष्यामि रुण्डिष्यावः रुण्डिष्यामः लोट् रुण्डतु रुण्डतात् रुण्डतां रुण्डन्तु रुण्ड रुण्डतात् रुण्डतं रुण्डत रुण्डानि रुण्डाव रुण्डानि रुण्डाव रुण्डाम लङ् अरुण्डत अरुण्डताम् अरुण्डन् अरुण्डः अरुण्डतम् अरुण्डत अरुण्डम् अरुण्डाव अरुण्डाम लिङ् रुण्डेत् रुण्डेतां रुण्डेयुः रुण्डेः रुण्डेतं रुण्डेत रुण्डेयं रुण्डेव रुण्डेम आशलिङ् रुण्ड्यात् रुण्ड्यास्तां रुण्ड्यासुः रुण्ड्याः रुण्ड्यास्तं रुण्ड्यास्त रुण्ड्यासं रुण्ड्यास्व रुण्ड्यास्म लुङ् अरुण्डीत् अरुण्डिष्टाम् अरुण्डिषुः अरुण्डीः अरुण्डिष्टम् अरुण्डिष्ट अरुण्डिषम् अरुण्डिष्व अरुण्डिष्म लृङ् अरुण्डिष्यत् अरुण्डिष्यताम् अरुण्डिशन् अरुण्डिशः अरुण्डिशतम् अरुण्डिशत अरुण्डिशम् अरुण्डिष्याव अरुण्डिष्याम सम्यक् लुडि इत्यपरे लुडि इत्येवं रूपेणापि केचन पठन्ति अतः तत्र कथं रूपाणि लुण्डति लुण्डतः लुण्डन्ति लुण्डसि लुण्डतः लुण्डतः लुण्डामि लुण्डामः लुण्डामि लुण्डावः लुण्डामः क्वचित् प्रान्तीयभाषासु अपि प्रयोगः क्रियते हिन्द्यां यथा अरे क्या लुण्डई कर रहा है अर्थात् चौर्यम् इति अर्थः भवति तत्र एवं खलु यद्यपि अभिन्नार्थोऽपि लोके प्रयुज्यते परन्तु संस्कृतेन लुण्ड नाम लुडि इति अपि केषाञ्चन मते स्तेयार्थे धातुः प्रयुज्यते इति भावः अस्तु ततः लुट् नैव लिट् लुलुण्ड लुलुण्डतुः लुलुण्डुः लुलुण्डिथ लुलुण्डथुः लुल्लुण्ड लुल्लुण्ड लुलुण्डिव लुलुण्डिम सम्यक् तदनन्तरं लोट् लुण्डिता लुण्डितारो लुण्डितारः लुण्डितासि लुण्डितास्थः लुण्डितास्थ लुण्डितास्मि लुण्डितास्वः लुण्डितास्मः लृट् लुण्डिष्यति लुण्डिष्यतः लुण्डिष्यन्ति लुण्डिष्यन्ति लुण्डिष्यसि लुण्डिष्यतः लुण्डिष्यतः लुण्डिष्यामि लुण्डिष्यावः लुण्डिष्यामः लोट् लुण्डतु लुण्डतात् लुण्डतां लुण्डन्तु लुण्ड लुण्डतात् लुण्डतं लुण्डत लुण्डानि लुण्डाव लुण्डाम लङ् अलुण्डत अलुण्डताम् अलुण्डन् अलुण्डः अलुण्डतम् अलुण्डत अलुण्डम् अलुण्डाव अलुण्डाम सम्यक् लिङ् लुण्डेत् लुण्डेतां लुण्डेयुः लुण्डेः लुण्डेतं लुण्डेत लुण्डेयं लुण्डेव लुण्डेम आशीर्लिङ् लुण्ड्यात् लुण्ड्यास्तं लुण्ड्यासुः लुण्ड्याः लुण्ड्यास्तं लुण्ड्यास्त लुण्ड्यासं लुण्ड्यास्व लुण्ड्यास्म तदनन्तरं लुङ् अलुण्डीत् अलुण्डिष्टाम् अलुण्डिषुः अलुण्डीः अलुण्डिष्टम् अलुण्डिष्ट अलुण्डिशम् अलुण्डिष्व अलुण्डिष्म ततः लङ् लृङ् अलुण्डिष्यत अलुण्डिष्यताम् अलुण्डिशन् अलुण्डिष्यः अलुण्डिष्यतम् अलुण्डिष्यत अलुण्डिष्यम् अलुण्डिष्याव अलुण्डिष्याम सम्यक् ततः अग्रे धातुः वर्तते व्याख्याता तु अग्रे चर्चां कुर्वन्नस्ति पठधातोः विषये ततः पूर्वं ये धातवः सन्ति तेषां विषये वयं रूपाणि वदामः स्फुटिर विशरणे अतः कथं रूपाणि स्फुट इति अवशिष्यते इर् इत्यस्य इर् इति संज्ञा वाच्या इत्यनेन इति संज्ञा भवति सम्यक् तर्हि स्फुट इति अवशिष्यते लघुपदगुणः भवति अतः स्फोटति विशरणार्थे अयं धातुः भवति स्फोटति स्फोटतः स्फोटन्ति स्फोटसि स्फोटतः स्फोटतः स्फोटामि स्फोटावः स्फोटामः लोट् पुस्फोट पुस्फुटतुः पुस्फुटुः पुस्फोटिथ पुस्फुटथुः पुस्फुट पुस्फोट पुस्फुटिव पुस्फुटिम लुट् स्फोटिता स्फोटितारो स्फोटितारः स्फोटितासि स्फोटितास्थ स्फोटितास्थ स्फोटितास्मि स्फोटितास्वः स्फोटितास्मः लृट् स्फोटिष्यति स्फोटिष्यतः स्फोटिष्यन्ति स्फोटिष्यसि स्फोटिष्यतः स्फोटिष्यतः स्फोटिष्यथः स्फोटिष्यामि स्फोटिष्यावः स्फोटिष्यामः लोट् स्फोटतु स्फोटतात् स्फोटतां स्फोटन्तु स्फोट स्फोटतात् स्फोटतं स्फोटत स्फोटानि स्फोटावः स्फोटामः स्फोटामः सम्यक् अग्रे अस्फोटत् अस्फोटताम् अस्फोटन् अस्फोटः अस्फोटतम् अस्फोटत अस्फोटम् अस्फोटाव अस्फोटाम इति लङ् लिङ् स्फोटेत् स्फोटेतां स्फोटेयुः स्फोटेः स्फोटितं स्फोटेत स्फोटेयं स्फोटेव स्फोटेम आशीर्लिङ् स्फुट्या स्फुट्यास्तां स्फुट्यासुः स्फुट्याः स्फुट्यास्तं स्फुट्यास्त स्फुट्यासं स्फुट्यास्व स्फुट्यास्म अग्रे लुङ् अस्ति लुङि विशेषः स्मार्यमाणः वर्तते ग्रन्थकारेण इरित्वादङ् वा इरितो वा नाम चिलेः अङ् विकल्पेन भवति अतः अङ्ः पक्षे
अस्फुटत् अस्फुटताम् अस्फुटताम् अस्फुटन् अस्फुटः अस्फुटतम् अस्फुटत अस्फुटम् अस्फुटाव अस्फुटाम अनाभावपक्षे अस्फोटित अस्फोटिष्टाम् अस्फोटिषु अस्फोटिः अस्फोटिष्टाम् अस्फोटिष्ट अस्फोटिषम् अस्फोटिष्व अस्फोटिष्म सम्यक् अग्रे कथयति अग्रे लृङ्लकारः अस्ति खलु अतः अस्फोटिष्यत स्फोटिष्यताम् अस्फोटिष्यन् अस्फोटिष्यः स्फोटिष्यतम् अस्फोटिष्यत अस्फोटिष्यम् अस्फोटिष्याव अस्फोटिष्याम अग्रे मूले कथयति स्फुटि इत्यपि केचित् इति त्वान्नुं स्फुण्टति अतः स्फुण्टति स्फुण्टतः स्फुण्टन्ति स्फुण्टसि स्फुण्टत्थः स्फुण्टत्थः स्फुण्टामि स्फुण्टावः स्फुण्टामः तदनन्तरम् अग्रे कथयति पुस्फुण्ट पुस्फुण्टित पुस्फुण्ट पुस्फुण्टतुः पुस्फुण्टुः पुस्फुण्टिथ पुस्फुण्टथुः पुस्फुण्ट पुस्फुण्ट पुस्फुण्टिव पुस्फुण्टिम लिटि अग्रे लुट् वर्तते स्फुण्टिता स्फुण्टितारो स्फुण्टितारः स्फुण्टितासि स्फुण्टितास्थः स्फुण्टितास्थः स्फुण्टितास्मि स्फुण्टितास्वः स्फुण्टितास्मः लृट् स्फुण्टिष्यति स्फुण्टिष्यतः स्फुण्टिष्यन्ति स्फुण्टिष्यसि स्फुण्टिष्यथः स्फुण्टिष्यथ स्फुण्टिष्यामि स्फुण्टिष्यावः स्फुण्टिष्यामः लोट् स्फुण्टतु स्फुण्टतात् स्फुण्टतां स्फुण्टन्तु स्फुण्टतात् स्फुण्टतं स्फुण्टत स्फुण्टं स्फुण्टानि स्फुण्टाव स्फुण्टाम लङ् अस्फुण्टत अस्फुण्टताम् अस्फुण्टन् अस्फुण्टः अस्फुण्टतम् अस्फुण्टत अस्फुण्टम् अस्फुण्टाव अस्फुण्टाम लिङ् स्फुण्टेत् स्फुण्टेतां स्फुण्टेयुः स्फुण्टेः स्फुण्टितं स्फुण्टेत स्फुण्टेयं स्फुण्टेव स्फुण्टेम शीर्लिङ्ग् स्फुण्ट्यात् स्फुण्ट्यास्तां स्फुण्ट्यासु स्फुण्ट्याः स्फुण्ट्यास्तं स्फुण्ट्यास्त स्फुण्ट्यास्म स्फुण्ट्यासं स्फुण्ट्यास्व स्फुण्ट्यास्म लुङ् अस्फुण्टीत् अस्फुण्टिष्टाम् अस्फुण्टिषुः अस्फुण्टीः अस्फुण्टिष्टाम् अस्फुण्टिष्टम् अस्फुण्टिष्ट अस्फुण्टिषम् अस्फुण्टिष्व अस्फुण्टिष्म लृङ् अस्फुण्टिष्यत् अस्फुण्टिष्यताम् अस्फुण्टिष्यन् अस्फुण्टिष्यः अस्फुण्टिष्यतम् अस्फुण्टिष्यत अस्फुण्टिष्यम् अस्फुण्टिष्याव अस्फुण्टिष्याम अग्रे कथयति पठव्यक्तायां वाचि इति पेठतुः पेठित अपठित अपाठित व्याख्याता कथयति पठधातोः लिटि अस्तु सः लिटि कथयन् अस्ति वयं लटि आदौ वदामः पठति पठतः पठन्ति पठसि पठतः पठत पठामि पठावः पठामः लिटि व्याख्याता कथयति पठधातोः अतुसादौ किति एत्वाभ्यासलोपौ तदाह पेठतुः पेठित इति पित्वेन अकित्वेऽपि थलि च सेटि इति एत्वाभ्यासलोपौ एतत् सर्वं पूर्वं पठितं वर्तते अतः लिटि रूपाणि वदामः पपाठ पेठतुः पेठुः पेठित पेठतुः पेठ पपाठ पपठ पेठिव पेठिमा सम्यक् लुट् आम् पठिता पठितारो पठितारः पठितासि पठितास्थ पठितास्थ पठितास्मि पठितास्वः पठितास्मः लृट् पठिष्यति पठिष्यतः पठिष्यन्ति पठिष्यसि पठिष्यतः पठिष्यत पठिष्यामि पठिष्यावः पठिष्यामः लोट् पठतु पठतात् पठतां पठन्तु पठतात् पठतं पठत पठानि पठाव पठामः पठाम लङ् अपठत् अपठताम् अपठन् अपठः अपठतम् अपठत अपठान् अपठम् अपठाव अपठाम लिङ् पठेत् पठेतां पठेयुः पठेः पठेतं पठेत पठेयं पठेव पठेम आशीलिङ् पठ्यात् पठ्यास्तां पठ्यासु पठ्यः पठ्यास्तं पठ्यास्त पठ्यासं पठ्यास्व पठ्यास्म सम्यक् लुङि तु मूले अपठीत अपाठीत् इति कथयति व्याख्याता कथयति अतो हलादेर्लघोः इति वृद्धिविकल्पः अतः अपठीत अपाठि अपाठि कथम् अपठीत अपाठीत अपठिष्टाम् अपाठिष्टाम् अपठिषुः अपठिषुः अपठीः अपाठीः अपठिष्टम् अपाठिष्टाम् अपठिष्ट अपाठिष्ट अपठिषम् अपाठिषम् अपठिष्व अपठिष्व अपाठिष्व अपठिष्व अपाठिष्व अपठिष्म अपाठिष्म तदनन्तरं लृङ् अपठिष्यत अपठिष्यताम् अपठिष्यम् अपठिष्यन् अपठिष्यः अपठिष्यतम् अपठिष्यत अपठिष्यम् अपठिष्याव अपठिष्याम सम्यक् अग्रे वठस्थौल्ये इत्यस्ति तत्र कथयति अग्रे लिटः रूपं कथयति परन्तु वयम् आदौ
लटः रूपाणि वदामः। वठति वठतः वठन्ति वठसि वठतः वठत वठामि वठावः वठामः। सम्यक्। लीटिरूपमेकं प्रदत्तं वर्तते। ववठथुः मध्यमपुरुषस्यापि दत्तं वर्तते। ववठिथ कथयति व्याख्याता। स्थौल्यं स्थूलीभवनम् अर्थं कथयति। अकर्मकः धातुः एषः। अग्रे कथयति न शसदवादिगुणानाम् इति एत्वाभ्यासलोपनिषेधः इति मत्वा आह ववठथुः ववटिथ इति। सम्यक्। तर्हि वदामः लिटि अपि रूपाणि। ववाठ इति प्रथमपुरुषस्य एकवचने। तदनन्तरं ववठथुः ववठुः ववठिथ ववठथुः ववठ ववाठ ववठ ववठि ववठिम। सम्यक्। अणलुत्तमो वा इत्यपि स्मर्तव्यं। लुट् आम् वठिता वठितारो वठितारः वठितासि वठितास्तः वठितास्तः वठितास्मि वठितास्वः वठितास्मः। लृट् वठिष्यति वठिष्यतः वठिष्यन्ति वठिष्यसि वठिष्यतः वठिष्यतः वठिष्यामि वठिष्यावः वठिष्यामः। तदनन्तरं लोट् वठतु वठतात् वठतां वठन्तु वठ वठतात् वठतं वठत वठानि वठाव वठाम। लङ् अवठत् अवठताम् अवठन् अवठ अवठतम् अवठत अवठम् अवठाव अवठाम। लिङ् वठेत् वठेतां वठेयु वठेः वठेतं वठेत वठेयं वठेव वठेम। आशीर्लिङ् वठ्यात् वठ्यास्तां वठ्यात् वठ्यास्तां वठ्यासु वठ्या वठ्यास्तं वठ्यास्त वठ्यासं वठ्यास्व वठ्यास्म। लङ् विधिलिङ् नैव लुङ् लुङ् अतोहरादिर्लघुः अवाठीत अवठीत अवा यतोहि विकल्पेन वृद्धिः खलु अतः वृद्धियुक्तं रूपम् आदौ वदामः। तदभावे अनन्तरं द्वितीयं वदामः। अतः अवाठीत अवठीत अवाठिष्टाम् अवठिष्टाम् अवाठिषु अवठिषुः अवाठिः अवठीः अवाठिष्टम् अवठिष्टम् अवाठिष्ट अवठिष्ट अवाठिषम् अवठिषम् अवाठिष्व अवठिष्व अवाठिष्म अवठिष्म। तदनन्तरम् अग्रे मठ इति धातुः वर्तते। नैव अस्य लृङः अपि रूपं वक्तव्यं खलु। अवठिष्यत् अवठिष्यताम् अवठिष्यन् अवठिष्यः अवठिष्यतम् अवठिष्यत अवठिष्यम् अवठिष्याव अवठिष्याम। अग्रे धातुः वर्तते। व्याख्याता तु अन्यमेव विषयं कथयन्नस्ति। अस्तु। मठ मूले मठ मदनिवासयोः मदार्थे निवासार्थे च भवति। सम्यक्। मठति मठतः मठन्ति मठसि मठतः मठत मठामि मठावः मठामः। कर्मकः धातुः। अग्रे लिट् यत्वाभ्यासलोपौ च अत्र भविष्यतः तदपि स्मर्तव्यम्। ममाठ मेठतुः मेठुः मेठित मेठित मेठतुः मेठ मेठ ममाठ ममठ मेठिव मेठिम। लुट् मेठिता मेठितारो मेठितारः मेठितासि मेठितास्तः मेठितास्थ मेठितास्मि मेठितास्वः मेठितास्मः। लृट् मठिष्यति मठिष्यतः नैव नैव नैव। लुटि पुनः वदामि। मठिता मठितारो मठितारः मठितासि मठितास्तः मेठितास्थ मेठितास्मि मेठितास्वः मेठितास्मः। एवं लृट् मठिष्यति मठिष्यतः मठिष्यन्ति मठिष्यसि मठिष्यतः मठिष्यतः मठिष्यामि मठिष्यावः मठिष्यामः। लोट् मठतु मठतात् मठतां मठन्तु मठ मठतात् मठतं मठत मठानि मठाव मठाम। लङ् अमठत् अमठताम् अमठन् अमठ अमठतम् अमठत अमठम् अमठाव अमठाम। लङ् लिङ् मठेत् मठेतां मठेयु मठे मठेतं मठेत मठेयं मठेव मठेम। आशीर्लिङ् मठ्यात् मठ्यास्तां मठ्यासु मठ्याः मठ्यास्तं मठ्यास्त मठ्यासं मठ्यास्व मठ्यास्म। लुङि अतोहलादेर्लघुः इति स्मर्तव्यम्। अमाठीत् अमठीत् अमठिष्टाम् अमाठिष्टाम् अमठिष्टाम् अमाठिषुः अमठिषुः अमठि अमाठिः अमठीः अमाठिष्टम् अमठिष्टम् अमाठिष्ट अमठिष्ट अमाठिषम् अमठिषम् अमाठिष्व अमठिष्व अमाठिष्व अमठिष्म। सम्यक्। अग्रे कठकृत् नैव लृङ् अमठिष्यत् अमठिष्यताम् अमठिष्यन् अमठिष्यः अमठिष्यतम् अमठिष्यत अमठिष्यम् अमठिष्याव अमठिष्याम। सम्यक्। अग्रे कठकृत्स्रजीवने इति कथयति। कृत्स्रं नाम कष्टमयजीवनार्थे गम्यमाने अयं धातुः भवति। कथं रूपाणि
कठति कठतः कठन्ति कठसि कठतः कठत कठामि कठावः कठामः। ततः अग्रे लटि लिटि चकाठ चकटतुः चकट्टुः आदेशः जातः अस्ति, अतः हेत्वाभ्यासलोपो न भवतः। चकठित चकटथुः चकठ चकाठ चकठ चकठिव चकठिम न लुत्तमो वा सम्यक्। लुट् कठिता कठितारो कठितारः कठितासि कठितास्तः कठितास्तः कठितास्मि कठितास्वः कठितास्मः। लृट् कठिष्यति कठिष्यतः कठिष्यन्ति कठिष्यसि कठिष्यतः कठिष्यतः कठिष्यामि कठिष्यावः कठिष्यामः। लोट् कठतु कठतात् कठतां कठन्तु कठ कठतात् कठतं कठत कठानि कठाव कठाम। लङ् अकठत् अकठताम् अकठन् अकठः अकठतम् अकठत अकठम् अकठाव अकठाम। लिङ् कठेत् कठेतां कठेयो कठेः कठेतं कठित कठेयं कठेव कठेम। आशिलिङ् कठ्यात् कठ्यास्तां कठ्यासो कठ्यः कठ्यास्तं कठ्यास कठ्यासं कठ्यास्व कठ्यास्म। लुङ् अकाठीत् अकठीत् अकाठिष्टाम् अकठिष्टाम् अकाठिषु अकठिषु अकाठिः अकठीः अकाठिष्ट अकाठिष्टम् अकठिष्ठम् अकाठिष्ट अकठिष्ट अकाठिषम् अकठिषम् अकाठिष्व अकठिष्व अकाठिष्म अकाठिष्व अकठिष्व अकाठिष्म अकठिष्म सम्यक्। लृङ् अकठिष्यत अकठिष्यताम् अकठिष्यन् अकठिष्यः अकठिष्यतम् अकठिष्यत अकठिष्यम् अकठिष्याव अकठिष्याम। तदनन्तरम् अग्रे वर्तते रटपरिभाषणे। कथं रूपाणि रठ इत्येके इत्यपि अस्ति। अस्तु आदौ रट इत्यस्य वदामि प्रान्तस्य। रटति रटतः रटन्ति रटसि रटतः रटथ रटामि रटावः रटामः। लटि रराट रेटतुः रेटुः ररा रेटिथ रेटथुः रेट रराट ररट रेटिव रेटिम। लुट् रटिता रटितारो रटितारः रटितासि रटितास्तः रटितास्थ रटितास्मि रटितास्वः रटितास्मः। लृट् रटिष्यति रटिष्यतः रटिष्यन्ति रटिष्यसि रटिष्यतः रटिष्यतः रटिष्यामि रटिष्यावः रटिष्यामः। लोट् रटतु रटतात् रटतां रटन्तु रट रटतात् रटतं रटत रटानि रटाव रटाम। लङ् अरटत अरटताम् अरटन् अरटः अरटतम् अरटत अरटाम् अरटाव अरटाम। तदनन्तरं लिङ् रटेत रटेतां रटेयुः रटेः रटेतं रटेत रटेयं रटेव रटेम। आशिलिङ् रट्यात् रट्यास्तां रट्यासो रट्याः रट्यासं रट्यास्त रट्यासं रट्यास्व रट्यास्म। लुङ् अराटीत् अरटीत् अराटिष्टाम् अरटिष्टाम् अराटिषुः अरटिषुः अराटीः अरटीः अराटिष्टम् अरटिष्टम् अराटिष्ट अरटिष्ट अराटिषम् अरटिषम् अराटिष्व अरटिष्व अराटिष्म अरटिष्म। लृङ् अरटिष्यत अरटिष्यताम् अरटिष्युः अरटिष्यन् अरटिष्यः अरटिष्यतम् अरटिष्यत अरटिष्यम् अरटिष्याव अरटिष्याम। तदनन्तरं रठ इत्येके। तथा चेत् कथं रूपाणि रठति रठतः रठन्ति रठसि रठतः रठत रठामि रठावः रठामः। लिटि रराठ रेठतुः रेठुः रेठिथ रेठथुः रेठ रराठ ररठ रेठिव रेठिम। लुट् रठिता रठितारो रठितारः रठितासि रठितास्तः रठितास्थ रठितास्मि रठितास्वः रठितास्मः। लृट् रठिष्यति रठिष्यतः रठिष्यतः रठिष्यन्ति रठिष्यसि रठिष्यतः रठिष्यतः रठिष्यामि रठिष्यावः रठिष्यामः। लोट् रठतु रठतात् रठतां रठन्तु रठ रठतात् रठतं रठत रठानि रठाव रठाम। लङ् अरठत् अरठताम् अरठन् अरठः अरठतम् अरठत अरठम् अरठाव रठाम। ततः विधिनि रठेत रठेतां रठेयुः रठे रठेतं रठेत रठेयं रठेव रठेम। लङ् नैव आशिलिङ् रठ्यात् रठ्यास्तां रठ्यासुः रठ्यः रठ्यास्तं रठ्यास्त रठ्यासं रठ्यास्व रठ्यास्म। विधिलिङ् अराठीत् अरठीत् नैव लुङ् अराठीत् अरठीत् अराठिष्टाम् अरठिष्टाम् अराठिषुः अरठिषुः अराठीः अरठीः अराठिष्टम् अरठिषम् अराठिष्टम् अराठिष्ट अरठिष्ट अराठिषम् अरठिषम् अराठिष्व अरठिष्व अराठिष्म अरठिष्म। लृट्
अरठिष्यत अरठिष्यताम् अरठिष्यन् अरठिष्यः अरठिष्यतम् अरठिष्यत अरठिष्यम् अरठिष्याव अरठिष्याम सम्यक्। तदनन्तरं धातुः वर्तते हठ प्लुति षठत्वयोः। कथयति बलात्कारे इत्येके हठति जहाठ सम्यक्। प्लुतिः नाम तदेव उत्प्लवनम् इव भवति खलु। अतः कथं रूपाणि हठत् हठति हठथः हठन्ति हठसि हठथः हठथ हठामि हठावः हठामः। लिटि जहाठ जहठतुः जहठुः जहठिथ जहठथुः जहठ जहाठ जहठ जहठ जहठिव जहठिम। लुट् हठिता हठितारो हठितार हठितासि हठितास्थ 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 हठितास्मि हठितास्वः हठितास्मः। ततः लृट् हठिष्यति हठिष्यतः हठिष्यन्ति हठिष्यसि हठिष्यथः हठिष्यथ हठिष्यामि हठिष्यावः हठिष्यामः। लोट् हठतु हठतात् हठतां हठन्तु हठ हठतात् हठतं हठत हठानि हठानि हठाव हठाम। लङ् अहठत् अहठताम् अहठन् अहठः अहठतम् अहठत अहठम् अहठाव अहठाम। लिङ् हठेत् हठेतां हठेयुः हठेः हठेतं हठेत्थ हठेयं हठेव हठेम हठेयं हठेव हठेम। आशिलिङ् हठ्यात् हठ्यास्तां हठ्यासुः हठ्याः हठ्यास्तं हठ्यास्थ हठ्यासं हठ्यास्व हठ्यास्म। ततः लुङ् अहाठीत् अहठीत् अहाठिष्टाम् अहठिष्टम् अहठिष्टाम् अहठिषु अहाठिषुः अहठिषुः अहाठीः अहठीः अहाठिष्टम् अहठिष्टम् अहाठिष्ट अहठिष्ट अहाठिषम् अहाठिषम् अहठिषम् अहाठिष्व अहठिष्व अहाठिष्म अहठिष्म। सम्यक्। लृङ् अहठिष्यत् अहठिष्यताम् अहठिष्यन् अहठिष्यः अहठिष्यतम् अहठिष्यत अहठिष्यम् अहठिष्याव अहठिष्याम। सम्यक्। तदनन्तरम् अग्रे भवति रुठ लुठ उठ उपघाते इति धातुत्रयं वर्तते। रुठ लुठ उठ उपघाते कथयति ओठति नाम उठ इत्यस्य एकं रूपं ददाति ऊठ इत्येके ऊठति ऊठाञ्चकार। अस्तु क्रमशः रूपाणि वदामः। आदौ रुठ धातोः रूपाणि वदामः। लघुपदगुणः वर्तते अतः प्रकृते उपघातः नाम आघातविशेषः लघुपदगुणः भविष्यति। सम्यक्। अतः कथं रूपाणि रुठ इत्यस्य रोठति रोठतः रोठन्ति रोठसि रोठतः रोठतः रोठामि रोठावः रोठामः। तदनन्तरं रुरोठ रुरुठतुः रुरुठुः रुरोठित रुरुठथुः रुरुठ रुरोठ रुरुठिव रुरुठिम। सम्यक्। तदनन्तरम् अग्रे भवति लुट् रोठिता रोठितारो रोठितारः रोठितासि रोठितास्थः रोठितास्थ रोठितास्मि रोठितास्वः रोठितास्म। ततः लृट् रोठिष्यति रोठिष्यतः रोठिष्यन्ति रोठिष्यसि रोठिष्यथः रोठिष्यथः रोठिष्यामि रोठिष्यावः रोठिष्यामः। तदनन्तरं लोट् भवति खलु अग्रे रोठतु रोठतात् रोठतां रोठन्तु रोठ रोठतात् रोठतं रोठत रोठानि रोठाव रोठाम। लङ् अरोठत् अरोठताम् अरोठन् अरोठः अरोठतम् अरोठत अरोठम् अरोठाव अरोठाम। लिङ् रोठेत् रोठेतां रोठेयुः रोठेः रोठितं रोठेता रोठेयं रोठेव रोठेम। आशीर्लिङ् रुठ्यात् रुठ्यास्तां रुठ्यासुः रुठ्याः रुठ्यास्तं रुठ्यास्ता रुठ्यासं रुठ्यास्व रुठ्यास्म। लुङ् अरोठीत् अरोठिष्टाम् अरोठिषुः अरोठीः अरोठिष्टम् अरोठिष्ट अरोठिषम् अरोठिष्व अरोठिष्म। लृङ्
अरोठिष्यत् अरोठिष्यताम् अरोठिष्यन् अरोठिष्यः अरोठिष्यतम् अरोठिष्यत अरोठिष्यम् अरोठिष्याव अरोठिष्याम। सम्यक्। लुठ इत्यतः आरभ्य अग्रिमपाठे रूपाणि वदिष्यामः। सम्यक्। 37 धातुः लुठ एतावत् पर्यन्तम् अस्माभिः अद्य पठितं। सम्यक्। अत्रैव मङ्गलं कुर्मः। उपसंहरामः च एतं पाठं। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे एषः 86तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।